कर्तमेन प्रिया भूतां मयि शम्भवकर्दमा श्रियं वासय मे कुलय मातरं बद्धमारणीम् आपश्रयन्तो स्निग्धानि जिग्वेदव समेकदेवीं मातरं श्रियं वासय मे कुलये आर्द्रां मुष्करणीं मुष्यमिङ्गलां बद्धमारणीं चन्द्रां हिरण्मयीं लक्ष्मीं धातवेदमावहार्द्रां निष्करणीं विष्णुसुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मणसञ्जा श्रीकामस्तुतञ्जपेत् आनन्दकर्तवश्रीवासुदेव इति विश्वदहार्षयस्ते त्रयः पुत्रः स्वयं श्रीरेव देवताय बद्धानने बद्धवोरबद्धाक्षे पद्मशम्भवे त्वं मां भजस्व पद्माक्षे येन सौख्यं लवाम्यहम् अश्वदाये जघोदाये धनदाये महाधने धनं मे कुशलां देवे सर्वकामार्थसिद्धये पुत्रपौत्रधनन्दान्यं हस्तस्वाजाङ्गातं प्रजानां भवसि मातानाय आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमेषाणां सूर्याभां श्रियमेश्वरीं चन्द्रः सूर्याग्ने सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः जनमिन्द्रो बृहस्पतिर्वरुणं धनमश्वदेवैनदेयः सोमं भिवदवृत्रः सोमं धनस्य स्वामिनाय मह्यं ददातु सोमिनेन क्रोधानुसमात्सर्यं नलोभवनाशुभावतिः भवन्ति कृतपुण्यानां दक्षाणां श्रीसोक्तं जपेत् सदा वर्षन्तु देवी भावरे दिवो अभ्रस्य विद्युतः पुरोहन्तु सर्वबीजान्यव ब्रह्माद्विषोजः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनकोले त्वत्पादपद्मं मयि सन्निधत्स्वायासा पद्मासनः सा विपुलकटितटी पद्मपत्रायताक्षे गम्भीरपत्तनाभीस्तनाय भरणमिता शुभ्रवस्त्रोद्धरे या लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणगजितैः स्नापिता हिमकुम्भैः नित्यं सा पद्महस्ता मम वसतगृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्राय राजतनयां श्रीरङ्गदामेश्वरीं झासीभूतसमस्तदेववनिताय लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षाय लब्धभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर् जयलक्ष्मीर्सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्गशोभासमुपीतं द्रां चक्रैर्वहन्तीं कमलासनस्सां हालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्भां जगदीश्वरीं ताम् नमस्ते अष्टभगवन् विश्वेश्वराय महादेवाय त्रयम्भगाय त्रिपुरान्धगाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ ध्यातवेदसे सुनवामसोमरादीयतोनितः सनः परुषदति दुर्गाणि विश्वाय न वेव सिन्नं दुरिताद्यग्निहितामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेशां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे नमः। अग्ने त्वं वारयानव्यय अस्मान् स्वस्यभिरति दुर्गाणि विश्वाय पुष्यपुद्विद्बहुलानप्रभे भवादोगायतनयायुषं व्योहय दुर्गाणि नो विश्वः ध्यातवेदः सिन्दन्दनाभाधुरितादिपरिः मनसा गृणानो अस्माकं भोज्यपितादनूनाय रुदनाजितकं सहमानमुग्रमग्निकं वेम परमः सदस्थादस्वनः परुषदति दुर्गाणि विश्वाय श्यामद्देवो हति धुरितात्यग्निः प्रज्ञोष्टमीभ्यो अध्वरेषु सनाश्च होतनभ्यः सशस्ये स्वाञ्छाः खेदरमं विप्रयस्वाय अस्मभ्यञ्च सौभगमायुधिष्वाय भोगदृष्टामयजनिषिक्तं तवेन्द्रविष्णुरणसञ्चरेमाय नाकस्य पृश्रामपि संवसानाय वैष्णवीं लोकयहमाधयन्ताय कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। पापविश्रामयमवः स्थानमुद्धेदधातनां हेरणाय चक्षुषे यवश्यवतमोरसहारस्य समर्पयामि समर्पयामि पादयोः पाद्यं समर्पयामि नवरत्नखचितसिंहासनं समर्पयामि।